ओम श्री गुरुभ्यो नमः। हरिः ओम। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मंगां भाजानिरीश्वरः। पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। ययेतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः। सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। इति मार्कण्डेयकृत श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्।